हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवेत्युषतां कांसोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसात्मलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानि दन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मराश्रयेऽस्मिन् कीर्तिमूर्धं ददातु मे क्षुत्पिपाशामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वान् निर्नुत मे गृहात् गन्धद्वारान्दुराधृशां नित्यपुष्टाङ्गरीषणीम् ईश्वरेकुं सर्वभूतानां तामिहोपह्वये श्रियं श्रेर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतुं वाचः सत्यमशीमहि पशूनाको रूपमन्नस्य मयश्रेयश्रयतां यशः कर्तमेन प्रजाभूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रजन्तस्निग्धानि चिक्लेकपसमे गृहे नित्यदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः कर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहम् महादेव्यै च